पितृस्तोत्रम्। श्रीगारुडे महापुराणे पितृस्तोत्रे रुचिस्तोत्रं नाम ऊननवतितमोऽध्यायान्तर्गतम्। रुचिरुवाच। नमस्येऽहं पितॄन् भक्त्या ये वसन्त्यधिदेवतं। देवैरपि हि तर्प्यन्ते ये श्राद्धेषु सधोत्तरैः। नमस्येऽहं पितॄन् स्वर्गे ये तर्प्यन्ते महर्षिभिः। श्राद्धैर्मनोभयैर्भक्त्या भुक्तिमुक्तिमभीप्सुभिः। नमस्येऽहं पितॄन् स्वर्गे सिद्धाः सन्तर्पयन्ति यान्। श्राद्धेषु दिव्यैः सकलैः रूपहारैरनुत्तमैः। नमस्येऽहं पितॄन् भक्त्या येऽर्चयन्ते गुह्यकैर्दिवि। तन्मयत्वेन वाञ्छिद्धिर्रिद्धिमात्यन्तिकीं परां। नमस्येऽहं पितॄन् मर्त्यैरर्चयन्ते भुवि ये सदा। श्राद्धेषु श्राद्धयाभीष्ट लोकपुष्टिप्रदायिनः। नमस्येऽहं पितॄन् विप्रैरर्च्यन्ते भुवि ये सदा। वाञ्छिताभीष्टलाभाय प्राजापत्यप्रदायिनः। नमस्येऽहं पितॄन् ये वै तर्पयन्तेरन्यवासिभिः। वन्यैः श्राद्धैर्यताहारैस्तपोनिर्धूतकल्मषैः। नमस्येऽहं पितॄन् विप्रैर्नैष्ठिकैर्धर्मचारिभिः। ये संयतात्मभिर्नित्यं सन्तर्प्यन्ते समाधिभिः। नमस्येऽहं पितॄन् श्राद्धे राजन्यास्तर्पयन्ति यान्। कव्यैरशेषैर्विधिवल् लोकद्वयफलप्रदान्। नमस्येऽहं पितॄन् वस्यैरर्च्यन्ते भुवि ये सदा। स्वकर्माभिरतैर्नित्यं पुष्पधूपान्नवारिभिः। नमस्येऽहं पितॄन् श्राद्धे शूद्रैरपि च भक्तितः। सन्तर्प्यते जगत्कृत्स्नं नाम्नाख्याताः सुकालिनः। नमस्येऽहं पितॄन् श्राद्धे पाताले ये महासुरैः। सन्तर्प्यन्ते सुधाहारस्त्यक्तदम्भमदैः सदा। नमस्येऽहं पितॄन् श्राद्धैरर्च्यन्ते ये रसातले। भोगैरशेषैर्विधिवन् नागैः कामानभीप्सुभिः। नमस्येऽहं पितॄन् श्राद्धैः सर्पैः सन्तर्पितान् सदा। तत्रैव विधिवन्मन्त्र भोगसम्पत्समन्वितैः। पितॄन् नमस्ये निवसन्ति साक्षात् ये देवलोकेऽथ महीतले वा। तथान्तरिक्षे च सुरारिपूज्यास्ते वै प्रतीक्षन्तु मयोपनीतं। पितॄन् नमस्ये परमार्थभूता ये वै विमाने निवसन्त्यमूर्ताः। यजन्ति यानस्तमलैर्मनोभिर्योगीश्वराः क्लेशविमुक्तिहेतून्। पितॄन् नमस्ये दिवि ये च मूर्ताः स्वधा भुजः काम्यफलाभिसन्धौ। प्रदानसक्ताः सकलेप्सितानां विमुक्तिदायेनभिसंहितेषु। तृप्यन्तु तेऽस्मिन् पितरः समस्ता इच्छावतां ये प्रदिशन्ति कामान्। सुरत्वमिन्द्रत्वमितोऽधिकं वा गजास्वरत्नानि महागृहाणि। सोमस्य ये रश्मिषु योऽर्कबिम्बे शुक्ले विमाने च सदा वसन्ति। तृप्यन्तु तेऽस्मिन् पितरोन्नतो यैर्गन्धादिना पुष्टिमितो व्रजन्तु। येषां हुतेऽग्नौ हविषा च तृप्तिर्ये भुञ्जते विप्रशरीरसंस्थाः। ये पिण्डदानेन मुदं प्रयान्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो यैः। ये खड्गमांसेन सुरैरभीष्टैः कृष्णैर्तिलैर्दिव्यमनोहरैश्च कालेन शाकेन महर्षिवर्यैः सम्प्रीणितास्ते मुदमत्र यान्तु।
कव्यान्यशेषाणि च यान्यभीष्टान् यतीव तेषां मम पूजितानां तेषां च सान्निध्यमिहास्तु पुष्प गन्धाम्बुभोज्येषु मया कृतेषु दिने दिने ये प्रतिगृह्णतेर्चां मासान्तपूज्या भुवि येष्टकासु ये वसत्सरान्तेऽभ्युदये च पूज्याः प्रयान्तु ते मे पितरोऽत्र तुष्टिं पूज्या द्विजानां कुमुदेन्दुभासो ये क्षत्रियाणां ज्वलनार्कवर्णाः तथा विशां ये कनकावदाता नीलीप्रभाः शूद्रजनस्य ये च तेऽस्मिन् समस्ता मम पुष्पगन्ध धूपाम्बुभोज्यादिनिवेदनेन तथाग्निहोमेन च यान्ति तृप्तिं सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः ये देवपूर्वाण्यभितृप्तहेतोर्श्रान्तिः कव्यानि शुभाहृतानि तृप्ताश्च ये भूतिसृजो भवन्ति तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः रक्षांसि भूतान्यसुरांस्तथोग्रात् त्रिवर्णाशयन्तु त्वशिवं प्रजानाम् आद्याः सुराणाममरेश पूज्यास्तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः अग्निस्वात्ता बर्हिखद आज्यपाः सोमपास्तथा व्रजन्तु तृप्तिं श्राद्धेऽस्मिन् पितरस्तर्पिता मया अग्निस्वात्ताः पितृगणाः प्राचीं रक्षन्तु मे दिशं तथा बहिर्खदः पान्तु यां यां मे पितरः सदा प्रतीचेमाज्यपास्तद्वदुदीचेमपि सोमपाः रक्षो भूतपिशाचेभ्यस्तथैवासुरदोषतः सर्वतः पितरो रक्षां कुर्वन्तु मम नित्यशः विश्वो विश्वभुगाराध्यो धर्मो धन्यः शुभाननः भूतिदो भूतिकृद्भूतिः पितॄणां ये गणा नव कल्याणः कल्यदः कर्ता कल्यः कल्यतराश्रयः कल्यता हेतुरन्घः षडिमेते गणाः स्मृताः वरो वरेण्यो वरदस्तुष्टिदः पुष्टिदस्तथा विश्वपाता तथा धाता सप्तैते च गुणाः स्मृताः महान् महात्मा महितो महिमावान् महाबलः गणाः पञ्च तथैवैते पितॄणां पापनाशनाः सुखदो धनदश्चान्यो धर्मदोऽन्यश्च भूतिदः पितॄणां कथ्यते चैव तथा गणचतुष्टयम् 31 पितृगणा यैर्व्याप्तमखिलं जगत् त एवात्र पितृगणास्तुष्यन्तु च मदाहितात् मार्कण्डेय उवाच एवं तु स्तुवतस्तस्य तेजसो राशिरुच्छ्रितः प्रादुर्बभूव सहसा गगनव्याप्तिकारकः तद्दृष्ट्वा सुमहत्तेजः समाच्छाद्य स्थितं जगत् जानुभ्यामवनीं गत्वा रुचिः स्तोत्रमिदं जगौ रुचिरुवाच अर्चितानाममूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षोणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्यचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितॄनप्योदधावपि नक्षत्राणां ग्रहाणां च वायवग्नयोर्नभस्तथा द्यावा पृथिव्योश्च तथा नमस्यामि कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु
स्वायंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम् अग्निसोममयं विश्वं यत एतदशेषतः ये च तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः। रुचिरुवाच नमस्येऽहं पितॄन् भक्त्या ये वसन्त्यधिदेवतं देवैरपि हि तर्प्यन्ते ये श्राद्धेषु स्वधोत्तरैः नमस्येऽहं पितॄन् स्वर्गे ये तर्प्यन्ते महर्षिभिः श्राद्धैर्मनोभयैर्भक्त्या भुक्तिमुक्तिमभीप्सुभिः नमस्येऽहं पितॄन् स्वर्गे सिद्धाः सन्तर्पयन्ति यान् श्राद्धेषु दिव्यैः सकलैः रूपहारैरनुत्तमैः नमस्येऽहं पितॄन् भक्त्या येऽर्चयन्ते गुह्यकैर्दिवि तन्मयत्वेन वाञ्छिद्धिर्रिद्धिमात्यन्तिकीं परां नमस्येऽहं पितॄन् मर्त्यैरर्चयन्ते भुवि ये सदा श्राद्धेषु श्राद्धयाभीष्ट लोकपुष्टिप्रदायिनः नमस्येऽहं पितॄन् विप्रैरर्च्यन्ते भुवि ये सदा वाञ्छिताभीष्टलाभाय प्राजापत्यप्रदायिनः नमस्येऽहं पितॄन्ये वै तर्पयन्तेरन्यवासिभिः वन्यैः श्राद्धैर्यताहारैस्तपोनिर्धूतकल्मषैः नमस्येऽहं पितॄन् विप्रैर्नैष्ठिकैर्धर्मचारिभिः ये संयतात्मभिर्नित्यं सन्तर्प्यन्ते समाधिभिः नमस्येऽहं पितॄन् श्राद्धै राजन्यास्तर्पयन्ति यान् कव्यैरशेषैर्विधिवल् लोकद्वयफलप्रदान् नमस्येऽहं पितॄन् वस्यैरर्च्यन्ते भुवि ये सदा स्वकर्माभिरतैर्नित्यं पुष्पधूपान्नवारिभिः नमस्येऽहं पितॄन् श्राद्धे शूद्रैरपि च भक्तितः सन्तर्प्यते जगत्कृत्स्नं नाम्नाख्याताः सुकालिनः नमस्येऽहं पितॄन् श्राद्धे पाताले ये महासुरैः सन्तर्प्यन्ते सुधाहारस्त्यक्तदम्भमदैः सदा नमस्येऽहं पितॄन् श्राद्धैरर्च्यन्ते ये रसातले भोगैरशेषैर्विधिवन् नागैः कामानभीप्सुभिः नमस्येऽहं पितॄन् श्राद्धैः सर्पैः सन्तर्पितान् सदा तत्रैव विधिवन्मन्त्र भोगसम्पत्समन्वितैः पितॄन् नमस्ये निवसन्ति साक्षात् ये देवलोकेऽथ महीतले वा तथान्तरिक्षे च सुरारिपूज्यास्ते वै प्रतीक्षन्तु मयोपनीतं पितॄन् नमस्ये परमार्थभूता ये वै विमाने निवसन्त्यमूर्ताः यजन्ति यानस्तमलैर्मनोभिर्योगीश्वराः क्लेशविमुक्तिहेतून् पितॄन् नमस्ये दिवि ये च मूर्ताः स्वधा भुजः काम्यफलाभिसन्धौ प्रदानसक्ताः सकलेप्सितानां विमुक्तिदायेनभिसंहितेषु तृप्यन्तु तेऽस्मिन् पितरः समस्ता इच्छावतां ये प्रदिशन्ति कामान् सुरत्वमिन्द्रत्वमितोऽधिकं वा गजास्वरत्नानि महागृहाणि सोमस्य ये रश्मिषु योऽर्कबिम्बे शुक्ले विमाने च सदा वसन्ति
तृप्यन्तु तेऽस्मिन् पितरोन्नतो यैर्गन्धादिना पुष्टिमितो व्रजन्तु येषां हुतेऽग्नौ हविषा च तृप्तिर्ये भुञ्जते विप्रशरीरसंस्थाः ये पिण्डदानेन मुदं प्रयान्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो यैः ये खड्गमांसेन सुरैरभीष्टैः कृष्णैर्तिलैर्दिव्यमनोहरैश्च कालेन शाकेन महर्षिवर्यैः सम्प्रीणितास्ते मुदमत्र यान्तु कव्यान्यशेषाणि च यान्यभीष्टान् यतीव तेषां मम पूजितानां तेषां च सान्निध्यमिहास्तु पुष्प गन्धाम्बुभोज्येषु मया कृतेषु दिने दिने ये प्रतिगृह्णतेऽर्चां मासान्तपूज्या भुवि येष्टकासु ये वसत्सरान्तेऽभ्युदये च पूज्याः प्रयान्तु ते मे पितरोऽत्र तुष्टिं पूज्या द्विजानां कुमुदेन्दुभासो ये क्षत्रियाणां ज्वलनार्कवर्णाः तथा विशां ये कनकावदाता नीलीप्रभाः शूद्रजनस्य ये च तेऽस्मिन् समस्ता मम पुष्पगन्ध धूपाम्बुभोज्यादिनिवेदनेन तथाग्निहोमेन च यान्ति तृप्तिं सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः ये देवपूर्वाण्यभितृप्तहेतोर्श्रान्तिकव्यानि शुभाहृतानि तृप्ताश्च ये भूतिसृजो भवन्ति तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः रक्षांसि भूतान्यसुरांस्तथोग्रात् त्रिवर्णाशयन्तु त्वशिवं प्रजानाम् आद्याः सुराणाममरेश पूज्यास्तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः अग्निस्वात्ता बर्हिखद आज्यपाः सोमपास्तथा व्रजन्तु तृप्तिं श्राद्धेऽस्मिन् पितरस्तर्पिता मया अग्निस्वात्ताः पितृगणाः प्राचीं रक्षन्तु मे दिशं तथा बहिर्खदः पान्तु यां यां मे पितरः सदा प्रतीचेमाज्यपास्तद्वदुदीचेमपि सोमपाः रक्षो भूतपिशाचेभ्यस्तथैवासुरदोषतः सर्वतः पितरो रक्षां कुर्वन्तु मम नित्यशः विश्वो विश्वभुगाराध्यो धर्मो धन्यः शुभाननः भूतिदो भूतिकृद्भूतिः पितॄणां ये गणा नव कल्याणः कल्यदः कर्ता कल्यः कल्यतराश्रयः कल्यता हेतुरन्घः षडिमे ते गणाः स्मृताः वरो वरेण्यो वरदस्तुष्टिदः पुष्टिदस्तथा विश्वपाता तथा धाता सप्तैते च गुणाः स्मृताः महान् महात्मा महितो महिमावान् महाबलः गणाः पञ्च तथैवैते पितॄणां पापनाशनाः सुखदो धनदश्चान्यो धर्मदोऽन्यश्च भूतिदः पितॄणां कथ्यते चैव तथा गणचतुष्टयम् एकत्रिंशत्पितृगणा यैर्व्याप्तमखिलं जगत् त एवात्र पितृगणास्तुष्यन्तु च मदाहितात् मार्कण्डेय उवाच एवं तु स्तुवतस्तस्य तेजसो राशिरुच्छ्रितः प्रादुर्बभूव सहसा गगनव्याप्तिकारकः तद्दृष्ट्वा सुमहत्तेजः समाच्छाद्य स्थितं जगत् जानुभ्यामवनीं गत्वा रुचिः स्तोत्रमिदं जगौ रुचिरुवाच अर्चितानाममूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षोणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः
सूर्यचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितॄनप्योदधावपि नक्षत्राणां ग्रहाणां च वायवग्नयोर्नभस्तथा द्यावा पृथिव्योश्च तथा नमस्यामि कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वायंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम् अग्निसोममयं विश्वं यत एतदशेषतः ये च तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः। रुचिरुवाच नमस्येऽहं पितॄन् भक्त्या ये वसन्त्यधिदेवतं देवैरपि हि तर्प्यन्ते ये श्राद्धेषु स्वधोत्तरैः नमस्येऽहं पितॄन् स्वर्गे ये तर्प्यन्ते महर्षिभिः श्राद्धैर्मनोभयैर्भक्त्या भुक्तिमुक्तिमभीप्सुभिः नमस्येऽहं पितॄन् स्वर्गे सिद्धाः सन्तर्पयन्ति यान् श्राद्धेषु दिव्यैः सकलैरूपहारैरनुत्तमैः नमस्येऽहं पितॄन् भक्त्या येऽर्चयन्ते गुह्यकैर्दिवि तन्मयत्वेन वाञ्छिद्धिर्रिद्धिमात्यन्तिकीं परां नमस्येऽहं पितॄन् मर्त्यैरर्चयन्ते भुवि ये सदा श्राद्धेषु श्राद्धयाभीष्ट लोकपुष्टिप्रदायिनः नमस्येऽहं पितॄन् विप्रैरर्च्यन्ते भुवि ये सदा वाञ्छिताभीष्टलाभाय प्राजापत्यप्रदायिनः नमस्येऽहं पितॄन् ये वै तर्पयन्तेरण्यवासिभिः वन्यैः श्राद्धैर्यताहारैस्तपोनिर्धूतकल्मषैः नमस्येऽहं पितॄन् विप्रैर्नैष्ठिकैर्धर्मचारिभिः ये संयतात्मभिर्नित्यं सन्तर्प्यन्ते समाधिभिः नमस्येऽहं पितॄन् श्राद्धै राजन्यास्तर्पयन्ति यान् कव्यैरशेषैर्विधिवल् लोकद्वयफलप्रदान् नमस्येऽहं पितॄन् वस्यैरर्च्यन्ते भुवि ये सदा स्वकर्माभिरतैर्नित्यं पुष्पधूपान्नवारिभिः नमस्येऽहं पितॄन् श्राद्धे शूद्रैरपि च भक्तितः सन्तर्प्यते जगत्कृत्स्नं नाम्नाख्याताः सुकालिनः नमस्येऽहं पितॄन् श्राद्धे पाताले ये महासुरैः सन्तर्प्यन्ते सुधाहारस्त्यक्तदम्भमदैः सदा नमस्येऽहं पितॄन् श्राद्धैरर्च्यन्ते ये रसातले भोगैरशेषैर्विधिवन् नागैः कामानभीप्सुभिः नमस्येऽहं पितॄन् श्राद्धैः सर्पैः सन्तर्पितान् सदा तत्रैव विधिवन्मन्त्र भोगसम्पत्समन्वितैः पितॄन् नमस्ये निवसन्ति साक्षात् ये देवलोकेऽथ महीतले वा तथान्तरिक्षे च सुरारिपूज्यास्ते वै प्रतीक्षन्तु मयोपनीतं पितॄन्नमस्ये परमार्थभूता ये वै विमाने निवसन्त्यमूर्ताः यजन्ति यानस्तमलैर्मनोभिर्योगीश्वराः क्लेशविमुक्तिहेतून्
पितॄन्नमस्ये दिव्ये च मूर्ताः स्वधा भुजः काम्यफलाभिसन्धौ प्रदानसक्ताः सकलेप्सितानां विमुक्तिदायेनभिसंहितेषु तृप्यन्तु तेऽस्मिन् पितरः समस्ता इच्छावतां ये प्रदिशन्ति कामान् सुरत्वमिन्द्रत्वमितोऽधिकं वा गजास्वरत्नानि महागृहाणि सोमस्य ये रश्मिषु योऽर्कबिम्बे शुक्ले विमाने च सदा वसन्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो यैर्गन्धादिना पुष्टिमितो व्रजन्तु येषां हुतेऽग्नौ हविषा च तृप्तिर्ये भुञ्जते विप्रशरीरसंस्थाः ये पिण्डदानेन मुदं प्रयान्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो यैः ये खड्गमांसेन सुरैरभीष्टैः कृष्णैर्तिलैर्दिव्यमनोहरैश्च कालेन शाकेन महर्षिवर्यैः सम्प्रीणितास्ते मुदमत्र यान्तु कव्यान्यशेषाणि च यान्यभीष्टान् यतीव तेषां मम पूजितानां तेषां च सान्निध्यमिहास्तु पुष्प गन्धाम्बुभोज्येषु मया कृतेषु दिने दिने ये प्रतिगृह्णतेऽर्चां मासान्तपूज्या भुवि येष्टकासु ये वसत्सरान्तेऽभ्युदये च पूज्याः प्रयान्तु ते मे पितरोऽत्र तुष्टिं पूज्या द्विजानां कुमुदेन्दुभासो ये क्षत्रियाणां ज्वलनार्कवर्णाः तथा विशां ये कनकावदाता नीलीप्रभाः शूद्रजनस्य ये च तेऽस्मिन् समस्ता मम पुष्पगन्ध धूपाम्बुभोज्यादिनिवेदनेन तथाग्निहोमेन च यान्ति तृप्तिं सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः ये देवपूर्वाण्यभितृप्तहेतोर्श्रान्तिकव्यानि शुभाहृतानि तृप्ताश्च ये भूतिसृजो भवन्ति तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः रक्षांसि भूतान्यसुरांस्तथोग्रात् त्रिवर्णाशयन्तु त्वशिवं प्रजानाम् आद्याः सुराणाममरेश पूज्यास्तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः अग्निस्वात्ता बर्हिखद आज्यपाः सोमपास्तथा व्रजन्तु तृप्तिं श्राद्धेऽस्मिन् पितरस्तर्पिता मया अग्निस्वात्ताः पितृगणाः प्राचीं रक्षन्तु मे दिशं तथा बहिर्खदः पान्तु यां यां मे पितरः सदा प्रतीचेमाज्यपास्तद्वदुदीचेमपि सोमपाः रक्षो भूतपिशाचेभ्यस्तथैवासुरदोषतः सर्वतः पितरो रक्षां कुर्वन्तु मम नित्यशः विश्वो विश्वभुगाराध्यो धर्मो धन्यः शुभाननः भूतिदो भूतिकृद्भूतिः पितॄणां ये गणा नव कल्याणः कल्यदः कर्ता कल्यः कल्यतराश्रयः कल्यता हेतुरन्घः षडिमे ते गणाः स्मृताः वरो वरेण्यो वरदस्तुष्टिदः पुष्टिदस्तथा विश्वपाता तथा धाता सप्तैते च गुणाः स्मृताः महान् महात्मा महितो महिमावान् महाबलः गणाः पञ्च तथैवैते पितॄणां पापनाशनाः सुखदो धनदश्चान्यो धर्मदोऽन्यश्च भूतिदः पितॄणां कथ्यते चैव तथा गणचतुष्टयम् 31 पितृगणा यैर्व्याप्तमखिलं जगत् त एवात्र पितृगणास्तुष्यन्तु च मदाहितात् मार्कण्डेय उवाच एवं तु स्तुवतस्तस्य तेजसो राशिरुच्छ्रितः प्रादुर्बभूव सहसा गगनव्याप्तिकारकः तद्दृष्ट्वा सुमहत्तेजः
समाच्छाद्य स्थितं जगत् जानुभ्यामवनीं गत्वा रुचिः स्तोत्रमिदं जगौ। रुचिरुवाच अर्चितानाममूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम्। इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षोणां तथान्येषां तान् नमस्यामि कामदान्। मन्वादीनां च नेतारः सूर्यचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितॄनप्योदधावपि। नक्षत्राणां ग्रहाणां च वायवग्नयोर्नभस्तथा द्यावा पृथिव्योश्च तथा नमस्यामि कृताञ्जलिः। प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वायम्भुवे नमस्यामि ब्रह्मणे योगचक्षुषे। सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम्। अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अग्निसोममयं विश्वं यत एतदशेषतः ये च तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः। तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः। रुचिरुवाच नमस्येऽहं पितॄन् भक्त्या ये वसन्त्यधिदेवतं। देवैरपि हि तर्प्यन्ते ये श्राद्धेषु स्वधोत्तरैः। नमस्येऽहं पितॄन् स्वर्गे ये तर्प्यन्ते महर्षिभिः। श्राद्धैर्मनोभयैर्भक्त्या भुक्तिमुक्तिमभीप्सुभिः। नमस्येऽहं पितॄन् स्वर्गे सिद्धाः सन्तर्पयन्ति यान्। श्राद्धेषु दिव्यैः सकलैः रूपहारैरनुत्तमैः। नमस्येऽहं पितॄन् भक्त्या येऽर्चयन्ते गुह्यकैर्दिवि। तन्मयत्वेन वाञ्छिद्धिर्रिद्धिमात्यन्तिकीं परां। नमस्येऽहं पितॄन् मर्त्यैरर्चयन्ते भुवि ये सदा। श्राद्धेषु श्राद्धयाभीष्ट लोकपुष्टिप्रदायिनः। नमस्येऽहं पितॄन् विप्रैरर्च्यन्ते भुवि ये सदा। वाञ्छिताभीष्टलाभाय प्राजापत्यप्रदायिनः। नमस्येऽहं पितॄन् ये वै तर्पयन्तेरन्यवासिभिः। वन्यैः श्राद्धैर्यताहारैस्तपोनिर्धूतकल्मषैः। नमस्येऽहं पितॄन् विप्रैर्नैष्ठिकैर्धर्मचारिभिः। ये संयतात्मभिर्नित्यं सन्तर्प्यन्ते समाधिभिः। नमस्येऽहं पितॄन् श्राद्धे राजन्यास्तर्पयन्ति यान्। कव्यैरशेषैर्विधिवल् लोकद्वयफलप्रदान्। नमस्येऽहं पितॄन् वस्यैरर्च्यन्ते भुवि ये सदा। स्वकर्माभिरतैर्नित्यं पुष्पधूपान्नवारिभिः। नमस्येऽहं पितॄन् श्राद्धे शूद्रैरपि च भक्तितः। सन्तर्प्यते जगत्कृत्स्नं नाम्नाख्याताः सुकालिनः। नमस्येऽहं पितॄन् श्राद्धे पाताले ये महासुरैः। सन्तर्प्यन्ते सुधाहारस्त्यक्तदम्भमदैः सदा। नमस्येऽहं पितॄन् श्राद्धैरर्च्यन्ते ये रसातले। भोगैरशेषैर्विधिवन् नागैः कामानभीप्सुभिः। नमस्येऽहं पितॄन् श्राद्धैः सर्पैः सन्तर्पितान् सदा।
तत्रैव विधिवन्मन्त्र भोगसम्पत्समन्वितैः पितॄन्नमस्ये निवसन्ति साक्षात् ये देवलोकेऽथ महीतले वा तथान्तरिक्षे च सुरारिपूज्यास्ते वै प्रतीक्षन्तु मयोपनीतं पितॄन्नमस्ये परमार्थभूता ये वै विमाने निवसन्त्यमूर्ताः यजन्ति यानस्तमलैर्मनोभिर्योगीश्वराः क्लेशविमुक्तिहेतून् पितॄन्नमस्ये दिव्ये च मूर्ताः स्वधा भुजः काम्यफलाभिसन्धौ प्रदानसक्ताः सकलेप्सितानां विमुक्तिदायेनभिसंहितेषु तृप्यन्तु तेऽस्मिन् पितरः समस्ता इच्छावतां ये प्रदिशन्ति कामान् सुरत्वमिन्द्रत्वमितोऽधिकं वा गजास्वरत्नानि महागृहाणि सोमस्य ये रश्मिषु योऽर्कबिम्बे शुक्ले विमाने च सदा वसन्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो यैर्गन्धादिना पुष्टिमितोऽव्रजन्तु येषां हुतेऽग्नौ हविषा च तृप्तिर्ये भुञ्जते विप्रशरीरसंस्थाः ये पिण्डदानेन मुदं प्रयान्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो यैः ये खड्गमांसेन सुरैरभीष्टैः कृष्णैर्तिलैर्दिव्यमनोहरैश्च कालेन शाकेन महर्षिवर्यैः सम्प्रीणितास्ते मुदमत्र यान्तु कव्यान्यशेषाणि च यान्यभीष्टान् यतीव तेषां मम पूजितानां तेषां च सान्निध्यमिहास्तु पुष्प गन्धाम्बुभोज्येषु मया कृतेषु दिने दिने ये प्रतिगृह्णतेऽर्चां मासान्तपूज्या भुवि येष्टकासु ये वसत्सरान्तेऽभ्युदये च पूज्याः प्रयान्तु ते मे पितरोऽत्र तुष्टिं पूज्या द्विजानां कुमुदेन्दुभासो ये क्षत्रियाणां ज्वलनार्कवर्णाः तथा विशां ये कनकावदाता नीलीप्रभाः शूद्रजनस्य ये च तेऽस्मिन् समस्ता मम पुष्पगन्ध धूपाम्बुभोज्यादिनिवेदनेन तथाग्निहोमेन च यान्ति तृप्तिं सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः ये देवपूर्वाण्यभितृप्तहेतोर्श्रान्तिकव्यानि शुभाहृतानि तृप्ताश्च ये भूतिसृजो भवन्ति तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः रक्षांसि भूतान्यसुरांस्तथोग्रात् त्रिवर्णाशयन्तु त्वशिवं प्रजानाम् आद्याः सुराणाममरेश पूज्यास्तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः अग्निस्वात्ता बर्हिखद आज्यपाः सोमपास्तथा व्रजन्तु तृप्तिं श्राद्धेऽस्मिन् पितरस्तर्पिता मया अग्निस्वात्ताः पितृगणाः प्राचीं रक्षन्तु मे दिशं तथा बहिर्खदः पान्तु यां यां मे पितरः सदा प्रतीचेमाज्यपास्तद्वदुदीचेमपि सोमपाः रक्षो भूतपिशाचेभ्यस्तथैवासुरदोषतः सर्वतः पितरो रक्षां कुर्वन्तु मम नित्यशः विश्वो विश्वभुगाराध्यो धर्मो धन्यः शुभाननः भूतिदो भूतिकृद्भूतिः पितॄणां ये गणा नव कल्याणः कल्यदः कर्ता कल्यः कल्यतराश्रयः कल्यता हेतुरन्घः षडिमे ते गणाः स्मृताः वरो वरेण्यो वरदस्तुष्टिदः पुष्टिदस्तथा विश्वपाता तथा धाता सप्तैते च गुणाः स्मृताः महान् महात्मा महितो महिमावान् महाबलः गणाः पञ्च तथैवैते पितॄणां पापनाशनाः सुखदो धनदश्चान्यो
धर्मदोऽन्यश्च भूतिदः पितॄणां कथ्यते चैव तथा गणचतुष्टयम् एकत्रिंशत्पितृगणा यैर्व्याप्तमखिलं जगत् त एवात्र पितृगणास्तुष्यन्तु च मदाहितात्। मार्कण्डेय उवाच एवं तु स्तुवतस्तस्य तेजसो राशिरुच्छ्रितः प्रादुर्बभूव सहसा गगनव्याप्तिकारकः तद्दृष्ट्वा सुमहत्तेजः समाच्छाद्य स्थितं जगत् जानुभ्यामवनीं गत्वा रुचिः स्तोत्रमिदं जगौ। रुचिरुवाच अर्चितानाममूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षोणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्यचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितॄनप्योदधावपि नक्षत्राणां ग्रहाणां च वायवग्नयोर्नभस्तथा द्यावापृथिव्योश्च तथा नमस्यामि कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वायम्भुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम् अग्निसोममयं विश्वं यत एतदशेषतः ये च तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः। रुचिरुवाच नमस्येऽहं पितॄन् भक्त्या ये वसन्त्यधिदेवतं देवैरपि हि तर्प्यन्ते ये श्राद्धेषु स्वधोत्तरैः नमस्येऽहं पितॄन् स्वर्गे ये तर्प्यन्ते महर्षिभिः श्राद्धैर्मनोभयैर्भक्त्या भुक्तिमुक्तिमभीप्सुभिः नमस्येऽहं पितॄन् स्वर्गे सिद्धाः सन्तर्पयन्ति यान् श्राद्धेषु दिव्यैः सकलैः रूपहारैरनुत्तमैः नमस्येऽहं पितॄन् भक्त्या येऽर्चयन्ते गुह्यकैर्दिवि तन्मयत्वेन वाञ्छिद्धिर्रिद्धिमात्यन्तिकीं परां नमस्येऽहं पितॄन् मर्त्यैरर्चयन्ते भुवि ये सदा श्राद्धेषु श्राद्धयाभीष्ट लोकपुष्टिप्रदायिनः नमस्येऽहं पितॄन् विप्रैरर्च्यन्ते भुवि ये सदा वाञ्छिताभीष्टलाभाय प्राजापत्यप्रदायिनः नमस्येऽहं पितॄन्ये वै तर्पयन्तेरन्यवासिभिः वन्यैः श्राद्धैर्यताहारैस्तपोनिर्धूतकल्मषैः नमस्येऽहं पितॄन् विप्रैर्नैष्ठिकैर्धर्मचारिभिः ये संयतात्मभिर्नित्यं सन्तर्प्यन्ते समाधिभिः नमस्येऽहं पितॄन् श्राद्धै राजन्यास्तर्पयन्ति यान् कव्यैरशेषैर्विधिवल् लोकद्वयफलप्रदान् नमस्येऽहं पितॄन् वस्यैरर्च्यन्ते भुवि ये सदा स्वकर्माभिरतैर्नित्यं पुष्पधूपान्नवारिभिः नमस्येऽहं पितॄन् श्राद्धे शूद्रैरपि च भक्तितः
संतर्प्यते जगत्कृत्स्नं नाम्नाख्याताः सुकालिनः। नमस्येऽहं पितॄन् श्राद्धे पाताले ये महासुरैः संतर्प्यन्ते सुधाहारस्त्यक्तदम्भमदैः सदा। नमस्येऽहं पितॄन् श्राद्धे रर्च्यन्ते ये रसातले भोगैरशेषैर्विधिवन् नागैः कामानभीप्सुभिः। नमस्येऽहं पितॄन् श्राद्धैः सर्पैः सन्तर्पितान् सदा तत्रैव विधिवन्मन्त्र भोगसम्पत्समन्वितैः। पितॄन् नमस्ये निवसन्ति साक्षात् ये देवलोकेऽथ महीतले वा तथान्तरिक्षे च सुरारिपूज्यास्ते वै प्रतीक्षन्तु मयोपनीतं। पितॄन् नमस्ये परमार्थभूता ये वै विमाने निवसन्त्यमूर्ताः। यजन्ति यानस्तमलैर्मनोभिर्योगीश्वराः क्लेशविमुक्तिहेतून्। पितॄन् नमस्ये दिवि ये च मूर्ताः स्वधा भुजः काम्यफलाभिसन्धौ प्रदानसक्ताः सकलेप्सितानां विमुक्तिदायेनभिसंहितेषु। तृप्यन्तु तेऽस्मिन् पितरः समस्ता इच्छावतां ये प्रदिशन्ति कामान्। सुरत्वमिन्द्रत्वमितोऽधिकं वा गजास्वरत्नानि महागृहाणि सोमस्य ये रश्मिषु योऽर्कबिम्बे शुक्ले विमाने च सदा वसन्ति। तृप्यन्तु तेऽस्मिन् पितरोन्नतो यैर्गन्धादिना पुष्टिमितो व्रजन्तु। येषां हुतेऽग्नौ हविषा च तृप्तिर्ये भुञ्जते विप्रशरीरसंस्थाः ये पिण्डदानेन मुदं प्रयान्ति। तृप्यन्तु तेऽस्मिन् पितरोन्नतो यैः ये खड्गमांसेन सुरैरभीष्टैः कृष्णैर्तिलैर्दिव्यमनोहरैश्च कालेन शाकेन महर्षिवर्यैः सम्प्रीणितास्ते मुदमत्र यान्तु। कव्यान्यशेषाणि च यान्यभीष्टान् यतीव तेषां मम पूजितानां। तेषां च सान्निध्यमिहास्तु पुष्प गन्धाम्बुभोज्येषु मया कृतेषु। दिने दिने ये प्रतिगृह्णतेऽर्चां मासान्तपूज्या भुवि येष्टकासु। ये वसत्सरान्तेऽभ्युदये च पूज्याः प्रयान्तु ते मे पितरोऽत्र तुष्टिं। पूज्या द्विजानां कुमुदेन्दुभासो ये क्षत्रियाणां ज्वलनार्कवर्णाः तथा विशां ये कनकावदाता नीलीप्रभाः शूद्रजनस्य ये च तेऽस्मिन् समस्ता मम पुष्पगन्ध धूपाम्बुभोज्यादिनिवेदनेन तथाग्निहोमेन च यान्ति तृप्तिं। सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः ये देवपूर्वाण्यभितृप्तहेतोर्श्रान्तिः कव्यानि शुभाहृतानि। तृप्ताश्च ये भूतिसृजो भवन्ति तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः। रक्षांसि भूतान्यसुरांस्तथोग्रात् त्रिवर्णाशयन्तु त्वशिवं प्रजानाम्। आद्याः सुराणाममरेश पूज्यास्तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः। अग्निस्वात्ता बर्हिखद आज्यपाः सोमपास्तथा व्रजन्तु तृप्तिं श्राद्धेऽस्मिन् पितरस्तर्पिता मया। अग्निस्वात्ताः पितृगणाः प्राचीं रक्षन्तु मे दिशं तथा बहिर्खदः पान्तु यां यां मे पितरः सदा। प्रतीचेमाज्यपास्तद्वदुदीचेमपि सोमपाः रक्षो भूतपिशाचेभ्यस्तथैवासुरदोषतः। सर्वतः पितरो रक्षां कुर्वन्तु मम नित्यशः। विश्वो विश्वभुगाराध्यो धर्मो धन्यः शुभाननः। भूतिदो भूतिकृद्भूतिः
पितॄणां ये गणा नव। कल्याणः कल्यदः कर्ता कल्यः कल्यतराश्रयः कल्यता हेतुरन्घः षडिमे ते गणाः स्मृताः वरो वरेण्यो वरदस् तुष्टिदः पुष्टिदस्तथा विश्वपाता तथा धाता सप्तैते च गुणाः स्मृताः। महान् महात्मा महितो महिमावान् महाबलः गणाः पञ्च तथैवैते पितॄणां पापनाशनाः। सुखदो धनदश्चान्यो धर्मदोऽन्यश्च भूतिदः पितॄणां कथ्यते चैव तथा गणचतुष्टयम्। एकत्रिंशत् पितृगणा यैर्व्याप्तमखिलं जगत् त एवात्र पितृगणास्तुष्यन्तु च मदाहितात्। मार्कण्डेय उवाच एवं तु स्तुवतस्तस्य तेजसो राशिरुच्छ्रितः प्रादुर्बभूव सहसा गगनव्याप्तिकारकः तद्दृष्ट्वा सुमहत्तेजः समाच्छाद्य स्थितं जगत् जानुभ्यामवनीं गत्वा रुचिः स्तोत्रमिदं जगौ। रुचिरुवाच अर्चितानाममूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम्। इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षोणां तथान्येषां तान् नमस्यामि कामदान्। मन्वादीनां च नेतारः सूर्यचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितॄनप्योदधावपि। नक्षत्राणां ग्रहाणां च वायवग्नयोर्नभस्तथा द्यावा पृथिव्योश्च तथा नमस्यामि कृताञ्जलिः। प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वायंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे। सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम्। अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अग्निसोममयं विश्वं यत एतदशेषतः ये च तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः। तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः। श्रीगारुणे महापुराणे पूर्वखण्डे प्रथमांशाख्ये आचारकाण्डे रुचिकृत पितृस्तोत्रम। प्रिय दर्शकों, पिठौरी अमावस्या के दिन महामुनि रुचि द्वारा रचित यह स्तोत्र गरुड़ पुराण से लिया गया है। इस स्तोत्र का पाठ श्रवण करने से पितृदेवता प्रसन्न होकर के घर में सुख शांति सौभाग्य आयु आरोग्य प्रदान करते हैं। आप अमावस्या के दिन इस स्तोत्र को अवश्य श्रवण करें। यदि हमारे चैनल में नए हैं तो चैनल को भी सब्सक्राइब करें, वीडियो को शेयर करें, लाइक करें। मिलते हैं एक और वीडियो में। जय श्री राम।